नमस्ते। आगामी गणेशचतुर्थ्यार्थं भवतः अथवा भवत्याः सङ्कल्पः किम्? नमो नमः मित्राणि। नमस्कारः। सर्वेभ्यः नमस्कारं। नमस्कार मित्राणि। नमस्ते। नमस्ते सर्वेभ्यः। नमः सर्वेभ्यः। मम नाम मानसी। अहं संस्कृतं पठितुम् इच्छामि। मम विनायकचतुर्थ्याः सङ्कल्पः अस्ति प्रतिदिनं संस्कृतभाषायाम् एकं नूतनं शब्दं ज्ञातुम् इच्छामि। नमस्कारः। मम नाम आनन्द इति। अहं कर्नाटका पवर् कार्पोरेशन् लिमिटेड् कार्यशालायां मुख्यवित्त अधिकारिरूपेण कार्यं करोमि। आगामी एकवर्षस्य सङ्कल्पः द्विसङ्कल्पः। एकसङ्कल्पः अस्ति संस्कृतस्य सम्भाषणं च संस्कृतस्य पठनेन दीक्षितं पारङ्गत्वम् अर्जयिष्यम् अहम् इच्छामि। द्वितीयसङ्कल्पः वित्तविषये तन्त्रज्ञानस्य विश्लेषणं च तन्त्रज्ञानस्य अन्वेषणं च तन्त्रज्ञानस्य उपयोगम् अहं कर्तुम् इच्छामि। धन्यवादः। नमो नमः मित्राणि। मम नाम श्रीपादः। आगामी गणेशचतुर्थीतः अहं सम्यक् खलु प्रसङ्गे प्रतिशनिवासरे एकः सुभाषितं भावार्थसहितं वक्तुमिच्छति इति मम सङ्कल्पः। नमस्कार मित्राणि। विश्ववसुसंवत्सरस्य गणेशचतुर्थीविषये अहं प्रतिसप्ताहं सम्यक् खलु समूहमध्ये पतञ्जलियोगसूत्राणां चर्चां व्याख्यानां च कर्तुं दृढसङ्कल्पं स्वीकरोमि। अहं प्रतिज्ञा करिष्यामि आगामी गणेशचतुर्थी पूर्वे अहं संस्कृतभाषे सम्भाषणं करोमि। तदर्थम् अहं प्रतिदिनम् एकं संस्कृतकथां पठामि। नमस्कारं। मम नाम हितेन्द्र। अहं सिङ्गापुर् नगरे वसामि। आगामी गणेशचतुर्थी पर्वणस्य मम सङ्कल्पः अस्ति अधिकं संस्कृतं पठिष्यामि, संस्कृतं वदामि च। नमस्ते। मम नाम देवलः अस्ति। अहं मराठीजनः आयर्लेण्डे निवसामि। संस्कृतभाषा मम विद्यालयकालात् एव रुचिकरा भाषा अस्ति। मम स्वप्नः अस्ति अहं संस्कृतभाषायां प्रवाहवान् अस्मि। गणेशचतुर्थी अवसरे सङ्कल्पं कर्तुम् इच्छामि। आगामी वर्षे 2026 तमे गणेशचतुर्थीपर्यन्तम् अहं संस्कृतव्याकरणे वाक्यरचनायां च कुशलः भविष्यामि। तथा च कालक्रमे अहं संस्कृतभाषायां केनापि सह वार्तालापं कर्तुं समर्थः भवितुम् इच्छामि। अहं युष्मान् सर्वान् हर्षपूर्णस्य समृद्धस्य च गणेशचतुर्थीकस्य शुभकामनाः प्रेषयामि। नमस्ते सर्वेभ्यः। मम नाम नमिता। अहं गणेशचतुर्थी प्रयुक्ते एकं नूतनसङ्कल्पं करोमि। सम्यक् खलु समूहकार्येषु सक्रियपात्रं स्वीकरोमि। लघुभाषणं दास्यामि। नमः सर्वेभ्यः। अहमस्मि उदय चल्लापल्ली। अहं पुण्यनगरनिवासी अस्मि। अस्मिन् वर्षे मम लक्ष्यं किम् इत्युक्ते भगवद्गीता पठनं कर्तुम् इच्छामि। न केवलं भगवद्गीतायाः पठनम् अपि च विविधव्याख्यानैः भगवद्गीता पठनं कर्तुम् इच्छामि। आदौ शङ्कराचार्यैः लिखितं भाष्यं स्वीकृत्य पठितुमिच्छामि। तदनन्तरम् अन्यभाष्यानि अपि पठितुम् अस्मिन् वर्षे इच्छामि। तदेव मम लक्ष्यमस्ति अस्मिन् वर्षे। वागीशाद्या सुमनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्यासु तन्नमामि गजाननम्। भाद्रपदमासस्य शुक्लचतुर्थ्यां विनायकचतुर्थी वयम् आचरामः।
महागणाधिपतिः सः ब्रह्मणस्पतिः इत्यपि प्रख्यातः वर्तते। विद्याभ्यासे तस्य अनुग्रहः तु भवेदेव। अस्माकं नास्ति कोऽपि गतिः तं विना। अस्मिन् गणेशचतुर्थी समये विद्वद्लोके अत्यन्तं विशेषदिनं वर्तते। कुतः इति चेत् शृङ्गगिर्यां शङ्करमठे महागणपतिवाक्यार्थविद्वत्सभा भविष्यति प्रतिसंवत्सरं गणेशचतुर्थ्यां प्रारभ्य। सर्वदा अस्मिन् पर्वे यद्यपि अहं अन्तर्जाले चलच्चित्राणि पश्यामि, मे मनसि चिन्तयामि अहमपि तत्र भवेयम् इति। तत् वास्तवं भवितुं योगः अपेक्षितः, परन्तु चिन्तितं को कष्टः। मम सङ्कल्पः एषः वर्तते, शास्त्राणाम् अध्ययनं, तत्रापि न्यायव्याकरणशास्त्राणाम् अध्ययनं कुर्यामिति। संस्कृतभाषायाः वर्धनं भवेत्, तत्रापि मम किञ्चिदपि योग्यदानं भवेत् इत्यपि मम आशा वर्तते। सम्यक् खलु अस्माकं गणस्य एकसंवत्सरकालम् अभवत्, महान् सन्तोषः। माता सरस्वती अस्माकं सर्वाणि न्यायकामनानि पूरयतु। धन्यवादः। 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 जयतु संस्कृतं, जयतु भारतम्। जय हिंद, वंदे मातरम। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गणेशचतुर्थ्याः शुभाशयः। भगवान् गणेशः भवतः जीवनः सुखसमृद्ध्याः पूरयतु। आगामी गणेशचतुर्थी पर्वणस्य शुभाशयाः। भवतः सङ्कल्पः किम्?